ॐ पार्वत्युवाच भगवन्स्त्वं परो देवः सर्वज्ञः सर्वपूजितः त्वल्लिङ्गमर्चितं देवैः ब्रह्मसूर्यादिकैरपि लभतेऽभिमतां सिद्धिं त्वामभ्यर्च्य वरप्रद त्वं जन्म मृत्युरहितः स्वयंभूः सर्वशक्तिमान् सदा ध्यायसि किं स्वामिन् दिग्वासा मदनान्तकः तपश्चरसि कस्मात् त्वं जटिलो भस्मधूसरः किं वा जपसि देवेश परं कौतूहलं हि मे अनुग्राह्या प्रिया तेऽस्मि तत्त्वं कथय सुव्रत महादेव उवाच नेदं कस्यापि कथितं गोपनीयमिदं मम किन्तु वक्ष्यामि ते भद्रे त्वं भक्ता सुप्रियासि मे पुरा सत्ययुगे देवि विशुद्धमतयोऽखिलाः जपन्ति विष्णुमेवैकं ज्ञात्वा सर्वेश्वरेश्वरम् प्रयान्ति परमां वृद्धिम् ऐहिकामुष्मिकीं प्रिये यां न प्राप्ताः सुराः सर्वे ऋषयः क्लेशसंयुताः ते तां गतिं प्रपद्यन्ते ये नामकृतनिश्चयाः मन्मुखादपि संश्रुत्य देवा विष्णुबहिर्मुखाः वेदैः पुराणैः सिद्धान्तैः भिन्नैः विभ्रान्तचेतसः निश्चयं नाधिगच्छन्ति किं तत्त्वं किं परं पदम् तुलापुरुषदानाद्यैः अश्वमेधादिभिर्मखैः वाराणसी प्रयागादितीर्थस्नानादिभिः प्रिये गयाश्राद्धादिभिः पित्र्यैः वेदपाठादिभिर्जपैः तपोभिरुग्रैः नियमैः यमैर्भूतदयादिभिः गुरुशुश्रूषणैः सत्यैः धर्मैर्वर्णाश्रमान्वितैः ज्ञानध्यानादिभिः सम्यक् चरितैः जन्मकोटिभिः न यान्ति तत्परं श्रेयो विष्णुं सर्वेश्वरेश्वरम् सर्वभावैः समाश्रित्य पुराणपुरुषोत्तमम् अनन्यगतयो मर्त्या भोगिनोऽपि परन्तपे ज्ञानवैराग्यरहिता ब्रह्मचर्यादिवर्जिताः सर्वधर्मोज्झिता विष्णोः नाममात्रैकजल्पिनः सुखेन यां गतिं यान्ति न तां सर्वेऽपि धार्मिकाः स्मर्तव्यः सततं विष्णुः विस्मर्तव्यो न जातुचित् सर्वे विधिनिषेधाः स्युः एतस्यैव हि किङ्कराः किं तु ब्रह्मादयो देवा ऋषयश्च निरंहसः निर्भयं विष्णुनाम्ना वै यथेष्टं पदमागताः अलब्ध्वा च आत्मनः पूजां सम्यगाराधितो हरिः मयास्मादपि च श्रेष्ठा वाञ्छिताहं कृतात्मना ततः साक्षात् जगन्नाथः प्रसन्नो भक्तवत्सलः अंशांशेन आत्मनैव एतान् पूजयामास केशवः देवान् पितॄन् द्विजान् हव्यकव्याद्यैः करुणामयः ततः प्रभृति पूज्यन्ते त्रैलोक्ये सचराचरे ब्रह्मादयः सुराः सर्वे प्रसादात् शार्ङ्गधन्वनः मां चोवाच यथा मत्तः पूज्यः श्रेष्ठो भविष्यसि त्वामाराध्य तथा शम्भो ग्रहीष्यामि वरं सदा द्वापरादौ युगे भूत्वा कलयामानुपादिषु स्वागमैः कल्पितैस्त्वं च जनान् मद्विमुखान् कुरु मां च गोपय येन स्यात् सृष्टिरेषोत्तरोत्तरा
ततस्तं प्रणिपत्याहमवोचं परमेश्वरम् ब्रह्महत्या सहस्रस्य पापं शाम्येत् कथञ्चन न पुनस्तदविज्ञानं कल्पकोटिशतैरपि तस्मान्मया कृता स्पर्धा पवित्रः स्यां कथं हरे तन्मे कथय गोविन्द प्रायश्चित्तं यदीच्छसि ततः प्रसन्नो भगवान् अवोचत्तत्त्वमात्मनः येनाहमधिकस्तस्मात् अभवं नगनन्दिनि तमेव तपसा नित्यं भजामि स्तौमि चिन्तये तेनाद्वितीयमहिमा जगत्पूज्योऽस्मि पार्वती पार्वत्युवाच तन्मे कथय देवेश यथाहमपि शङ्कर सर्वेश्वरी निरुपमा तव स्यां सदृशी प्रभो महादेवमुवाच साधु साधु त्वया पृष्टं विष्णोर्भगवतः प्रिये नाम्नां सहस्रं वक्ष्यामि मुख्यं त्रैलोक्यमुक्तिदम् ॐ अस्य श्रीविष्णोर्नाम सहस्रस्तोत्रस्य श्रीमहादेवऋषिः अनुष्टुप्छन्दः परमात्मा देवता ह्रीं बीजं श्रीं शक्तिः क्लीं कीलकं चतुर्वर्गधर्मार्थकाममोक्षार्थे जपे विनियोगः ॐ वासुदेवाय विद्महे महाहंसाय धीमहि तन्नो विष्णुः प्रचोदयात् अङ्गन्यासकरन्यासविधिपूर्वं यदा पठेत् तत्फलं कोटिगुणितं भवत्येव न संशयः श्रीवासुदेवः परं ब्रह्मेति हृदयं मूलप्रकृतिरिति शिरः महावराह इति शिखा सूर्यवंशध्वज इति कवचं ब्रह्मादिकाम्यलालित्य जगदाश्चर्यशैशवम् इति नेत्रम् पार्थार्थखण्डिताशेष इत्यस्त्रम् नमो नारायणायेति न्यासं सर्वत्र कारयेत् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धशुद्धसत्त्वाय महाहंसाय धीमहि तन्नो देवः प्रचोदयात्।